सुब्रह्मण्यमूलमन्त्रं ॐ भजद्भुवे नमः षष्टिदेवीमन्त्रम् ॐ ह्रीं षष्टिदेव्ये स्वाहा सुब्रह्मण्यगायत्रीमन्त्रम् ॐ षडाननाय वित्महे शक्तिहस्ताय धीमहि तन्नो स्कन्दप्रचोदयात् सुब्रह्मण्यद्वादशनामम् ॐ सेनान्यै नमः ॐ क्रौञ्चरये नमः ॐ षण्मुखाय नमः ॐ गुहाय नमः ॐ ॐ कार्तिकेयाय नमः ॐ स्वामिने नमः ॐ बालरूपाय नमः मुरुकाय नमः ॐ ग्रहाग्रण्यै नमः ॐ शक्तिदत्याराय नमः ॐ चाडप्रियाय नमः षष्टिदेवीस्तुति षष्ठांशं प्रकृते शुद्धाम् प्रदिष्टाप च सुप्रभां सपुत्रतां च शुभदां दयारूपां जगत्प्रसं श्वेतचम्पकवर्णाभ्यां रत्नभूषणभूषितां पवित्ररूपां परमां देवसेनां परे भजे